ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। 25,200तमः वर्षः आगतप्रायः समक्षमेवास्ति। 25,200तमवर्षस्य जान्युआरि मासस्य 26 दिनाङ्के अस्माकं संविधानप्रवर्तनस्य 75 वर्षाणि पूर्णानि भविष्यन्ति। अयं च अस्माकं सर्वेषां कृते गौरवविषयः अस्ति। अस्माकं संविधान निर्मातृभिः यत् संविधानम् अस्मभ्यं समर्पितं तत् प्रत्येकस्मिन् चरणे योग्यं संवृत्तम्। संविधानम् अस्माकं मार्गदर्शकरूपम् अस्ति। एतद्धि भारत संविधानम् एव येन कारणेन अद्य अहमत्रास्मि, भवद्भिः सम्भाषमाणोऽस्मि। ऐषमः नवम्बर मासस्य 26 दिनाङ्कात् संविधान दिवसाद् आरभ्य एकवर्षं यावत् प्रवर्तिष्यमाणानि कार्याणि समारब्धानि सन्ति। देशे नागरिकान् संविधानरिक्थेन सह योजयितुं constitution75.com इत्येतत् विशिष्टं वेबसाइट् इति वेब फलकं निर्मितमस्ति। अत्र भवन्तः संविधानस्य प्रस्तावनां पठन्तः स्वीयं वीडियो इति चलच्चित्रम् आरोपयितुं शक्नुवन्ति। विभिन्नासु भाषासु संविधानं पठितुं शक्नुवन्ति। संविधानविषये प्रश्नान् अपि प्रष्टुं शक्नुवन्ति। मन की बात प्रसारणस्य श्रोतॄन् विद्यालयेषु अधीयमानान् बालान् महाविद्यालयीयान् यूनश्च प्रति मम आग्रहः अस्ति यत् एतद् वेब फलकम् अवश्यं ते पश्यन्तु, तत्र च ते सहभागिनः भवन्तु। सखायः आगामि मासस्य 13 दिनाङ्कतः तीर्थराजे प्रयागे महाकुम्भः अपि समारप्स्यते। एतस्मिन् समये तत्र संगमतटे च सज्जताः प्रवर्तमानाः सन्ति। अहं स्मरामि अनतिचिरम् एव यदाहं प्रयागराजं गतः आसं तदा उदग्रयानेन सम्पूर्णं कुम्भक्षेत्रं दृष्ट्वा मनः प्रसन्नतां गतमासीत्। एतावत् विशालम्, एतावत् सुन्दरम्, एतादृशं च भव्यम्। सखायः महाकुम्भस्य विशेषता केवलम् एतस्य विशालस्वरूपेण नास्ति, अपि तु कुम्भस्य विशेषता एतस्य विविधतायामपि वर्तते। एतस्मिन् आयोजने कोटिशः जनाः एकत्रिताः भवन्ति। लक्षशः साधवः, सहस्राधिकाः परम्पराः, सहस्रशः सम्प्रदायाः, अनेकानि च साधुवृन्दानि, वस्तुतः प्रत्येकमपि एतस्मिन् आयोजने भागभूतः भवति। कुत्रापि भेदभावः अत्र न दृश्यते। कश्चन अपि ज्येष्ठः कनिष्ठः वा न भवति। अत्र अनेकतायाम् एकताया एतादृशं दृश्यं विश्वस्मिन् कुत्रापि दृष्टिगोचरं न भवति। अतएव अस्माकं कुम्भः एकतायाः महाकुम्भः अपि भवति। एतस्मिन् पर्याये महाकुम्भः अपि एकतायाः महाकुम्भपरं मन्त्रं शक्तं करिष्यति। अहं भवतः सर्वान् अपि कथयामि, यदा वयं कुम्भे सहभागं कुर्याम तदा एकतायाः आचरणपरं सङ्कल्पं कृत्वा एव प्रत्यागच्छेम। वयं समाजतः विभाजनस्य विद्वेषस्य च भावं नष्टं कर्तुमपि सङ्कल्पयाम। यदि अल्पैः शब्दैः कथयेयं तर्हि महाकुम्भस्य सन्देशः एकः स्यात् समग्र देशः। महाकुम्भस्य सन्देशः एकः स्यात् समग्र देशः। अन्यप्रकारेण यदि कथनीयं तर्हि कथयेयं गङ्गायाः अविरलप्रवाहः विभक्तः न भवेत् अस्मत् समाजः। गङ्गायाः अविरलप्रवाहः विभक्तः न भवेत् अस्मत् समाजः। सखायः ऐषमः प्रयागराजे देशतः विदेशेभ्यश्चापि श्रद्धालवः डिजिटल इति आङ्किकीय महाकुम्भस्य अपि साक्षिणः भविष्यन्ति। डिजिटल नेविगेशन अर्थात आङ्किकीय मार्गसूचकेन भवन्तः विभिन्नान् घट्टान् यावत् मन्दिराणि, साधूनां केन्द्राणि च गन्तुं सहायतां प्राप्स्यन्ति। एतदेव मार्गसूचकतन्त्रं भवतां वाहनस्थात्रं यावत् गन्तुं साहाय्यं करिष्यति। प्रप्रथमवारं कुम्भस्य आयोजने AI चैटबॉट इत्येतस्य प्रविधेः प्रयोगः भवेत्। AI चैटबॉट इत्येतस्य माध्यमेन 11 मितासु भारतीयभाषासु कुम्भसम्बद्धाः सर्वप्रकारिकाः सूचनाः प्राप्स्यन्ति।
एतस्मिन् चैटबोट इत्यत्र लिखित्वा उक्त्वा वा कथमपि सहायतायै प्रष्टुं शक्नुमः। सम्पूर्णं मेलाक्षेत्रम् AI पावर्ड् इति सुविधायुतैः चित्रग्राहकयन्त्रैः आवृतं क्रियमाणमस्ति। कुम्भक्षेत्रे यदि कश्चन परिचितः विलुप्तः जायेत तर्हि एतैः चित्रग्राहकयन्त्रैः तेषाम् अन्वेषणं सौविध्यकरं भवेत्। श्रद्धालवः तत्र आङ्किकीयेन लुप्तप्राप्तसम्बद्धकेन्द्रेण सुविधां प्राप्नुयुः। श्रद्धालूनां दूरभाषयन्त्रेषु प्रशासनस्वीकृतानां यात्रादीनां विवरणं, वासव्यवस्थाविवरणं, गृहवर्तिवासव्यवस्थायाश्च विवरणमपि प्रेषयिष्यते। भवन्तः अपि यदि महाकुम्भं गच्छेयुः तर्हि एतासां सुविधानां लाभम् अवश्यं स्वीकुर्वन्तु। अथ च हैशटैग इति उपयुज्य एकता का महाकुंभ इत्येतेन लेखांशेन सह स्वाकृष्टं भावचित्रम् अवश्यं प्रसारयन्तु। सखायः मन की बात अर्थात MKB इत्येतस्मिन् कार्यक्रमे अधुना KTB इत्यस्यापि वार्ता भवेत्। ये ज्येष्ठाः सन्ति, वृद्धाः वा सन्ति, तेषु बहवः KTB इत्येतस्य विषये न जानीयुः। परं यदि बालान् भवन्तः पृच्छन्ति चेत् KTB इति तेषु अति प्रसिद्धम् अस्ति। KTB अर्थात् क्रिश, त्रिश अथ बाल्टी बॉय इत्येतानि पात्राणि। कदाचित् भवन्तः जानीयुः अनुप्राणितचलचित्राणां बालप्रिया काचित् श्रृङ्खला अस्ति। तस्याः नाम अस्ति KTB, भारत है हम इति। एतस्य अधुना द्वितीया धारा अपि आगता अस्ति। एतानि त्रीणि अनुप्राणितानि पात्राणि अस्मान् भारतीय स्वतन्त्रता संग्रामस्य तेषां नायक नायिकानां विषये सूचयन्ति, येषाम् अधिका चर्चा न भवति। अनतिचिरम् एव एतस्य कार्यक्रमस्य सीजन 2 अर्थात् द्वितीया धारा विशेषरीत्या गोवा राज्ये आयोजिते अन्ताराष्ट्रिय चलचित्र महोत्सवे लोकार्पिता जाता। सर्वथा उत्कृष्ट विषयः एषः यत् अयं कार्यक्रमः भारतस्य अनेक भाषाभिः सह वैदेशिकभाषासु अपि प्रसारितः भवति। एषः कार्यक्रमः दूरदर्शनेन सह अन्येषु OTT पटलेषु अपि दर्शनार्थम् उपलब्धः भवति। सखायः अनुप्राणितानां चलचित्राणां, सामान्यचलचित्राणां, TV यन्त्रे च प्रसार्यमाणानां धारावाहिनीनां प्रसिद्धिः भारतस्य नूतनस्य रचना समन्वितस्य उद्योगजगतः क्षमतां प्रमाणयति। एतत् मनोरञ्जनक्षेत्रं न केवलं देशस्य प्रगतिविषये महत् योगदानं करोति, अपि तु अस्माकम् आर्थिकस्थितिमपि शिखराणि यावत् नयति। अस्माकं चलचित्रीयं मनोरञ्जनजगत् अति विशालमस्ति। देशस्य विविधभाषासु अत्र चलचित्राणि निर्मीयन्ते, रचनात्मिका सामग्री अत्र निर्मीयते। अहं स्वीयं चलचित्र मनोरञ्जनजगत् अपि एतदर्थं शुभकामनाभिः वर्धापयामि, यतः एतत् जगत् एकं भारतं श्रेष्ठं भारतम् इत्येनं भावं सशक्तम् अकरोत्। सखायः 24-द्विसहस्रतमे वर्षे वयं चलच्चित्रजगतः अनेकेषां प्रसिद्धानां जनानां शततमीं जयन्तीम् आचरन्तः स्मः। एताः विभूतयः भारतीयचित्रजगतः विश्वस्मिन् अभिज्ञानं कारितवत्यः। राज कपूर वर्येण चलच्चित्राणां माध्यमेन भारतस्य सॉफ्ट पावर इति मृदुशक्त्या विश्वं परिचायितम्। रफी वर्यस्य स्वरे तथा रसः आसीत् यत् प्रत्येकं मनः हरति स्म। तदीयः स्वरः अद्भुतः आसीत्। भक्तिगीतानि भवन्तु, प्रेम विरह गीतानि वा, प्रत्येकमपि भावः तेन स्वीयस्वरेण उज्जीवितः। कलाकाररूपेण तदीयस्य श्रेष्ठ व्यक्तित्वस्य अनुमानम् अनेन एव जायते, यतः अद्यतनी युवसन्ततिः अपि तस्य गीतानि पूर्वसङ्गीतप्रेमिवत् शृणोति। एतदेव अस्ति कालातीतकलायाः अभिज्ञानम्। भ्रातृस्वरूपः अक्किनेनी नागेश्वररावः तेलुगु चलच्चित्रजगत् शिखराणि यावत् प्रापितवान्। तदीयानि चलच्चित्राणि भारतीयपरम्पराः मूल्यानि च सुन्दरतया प्रास्तुवन्। तपन सिन्हा वर्यस्य चलच्चित्रैः समाजाय नूतना दृष्टि उपकल्पिता। तदीयेषु चलच्चित्रेषु सामाजिकचेतनायाः, राष्ट्रियैक्यतायाः सन्देशः भवति स्म। अस्माकं पूर्णाय चलच्चित्रोद्योगजगते एतासां विभूतीनां जीवनं प्रेरणादायी अस्ति। सखायः अहम् इतोपि एकां मनोमोदकरीं वार्तां श्रावयितुम् इच्छामि।
भारतस्य क्रिएटिव टैलेंट अर्थात रचनात्मक प्रतिभां विश्वस्य समक्षम् उपस्थापयितुम् एकः विशिष्टः स्वर्णावसरः आगम्यमानः अस्ति। आगामिनि वर्षे वयम् अस्माकं देशे प्रथमवारं वर्ल्ड ऑडियो विजुअल एंटरटेनमेंट समिट अर्थात वेव समिट इत्येतस्य विश्वव्यापिनः दृश्य श्रव्य मनोरंजन निर्मातृ सम्मेलनस्य आयोजनं करिष्यामः। भवन्तः सर्वेपि दावोस इत्येतस्य स्थानस्य विषये श्रुतवन्तः स्युः, यत्र विश्वस्य अर्थजगतः महारथिनः एकत्रिताः भवन्ति। तथैव वेव सम्मेलने विश्वतः सञ्चारमाध्यमानां मनोरञ्जनोद्योगजगतः च दिग्गजाः रचनाशीलाः जनाः भारतम् आगमिष्यन्ति। एतत् सम्मेलनं वैश्विक दृश्य सामग्री निर्मिति केन्द्रत्वेन भारतस्य प्रतिष्ठापनदिशि महत्वपूर्णः पदक्षेपः भवेत्। एतत् संसूचयन् अहं गर्वम् अनुभवामि यत् एतस्य सम्मेलनस्य सज्जतायाम् अस्माकं देशस्य दृश्य सामग्री निर्मातारः युवानः पूर्णमनोयोगेन संयुज्यमानाः सन्ति। यदा वयं $5 ट्रिलियन मिताम् अर्थव्यवस्थां कर्तुम् अग्रेसराः स्मः, तदा अस्माकं निर्मितिपरा अर्थव्यवस्था एकां नूतनां शक्तिं सम्मुखम् आनयति। अहं भारतस्य समग्रं मनोरंजन रचनात्मकोद्योग जगत् प्रति आग्रहं करोमि। भवन्तु नाम ते युवकलाकाराः अथवा प्रतिष्ठिताः कलाकाराः बॉलीवुड इत्येतेन सम्बद्धाः स्युः वा, क्षेत्रीयेण चलच्चित्रोद्योग जगता वा, टीवी अर्थात दृश्यवाहिनी क्षेत्रीयाः प्रविधिज्ञाः वा भवन्तु, अनुप्राणित कलायां निष्णाताः वा सन्तु, यांत्रिक क्रीडा क्षेत्रीयाः वा सन्तु, मनोरंजन प्रविधेः रचनात्मककर्तारः वा भवन्तु, भवन्तः सर्वेपि वेव समिट इत्येतस्मिन् सम्मेलने सहभागितां कुर्वन्तु। मम प्रियाः देशवासिनः, भवन्तः सर्वे जानन्ति एव यत् भारतीय संस्कृतेः प्रकाशः अधुना विश्वस्य प्रतिकोणं जायमानः अस्ति। अद्य त्रयाणां महाद्वीपानाम् एतादृशानां प्रयासानां विषये अहं भवतः सर्वान् सूचयामि। एते हि प्रयासाः अस्माकं सांस्कृतिकरिक्थस्य वैश्विक विस्तारक्रमे साक्षिणः सन्ति। एते सर्वेपि परस्परम् अतिदूरस्था वर्तन्ते, परं भारतं ज्ञातुम् अथ अस्माकं संस्कृतिम् अध्येतुं तेषाम् उत्साहः समानः अस्ति। सखायः, वर्णचित्राणां संसारः यावान् वर्णमयः भवति तावानेव सुन्दरः भवति। भवत्सु ये जनाः टीवी यन्त्रेषु मन की बात कार्यक्रमं पश्यन्तः सन्ति, ते अधुना कतिपयानि वर्णचित्राणि अत्र द्रष्टुमपि शक्नुयुः। एतेषु वर्णचित्रेषु अस्माकं देवीः, देवान्, नृत्यकलाः, महाविभूतिश्च दृष्ट्वा भवन्तः आनन्दम् अनुभवन्तः स्युः। एतेषु चित्रेषु भारते प्राप्यमानान् जीवजन्तून् अथ बहुविधं भवन्तः द्रष्टुं शक्नुयुः। एतेषु ताजमहल इत्येतस्य सुन्दरम् एकं चित्रं सम्मिलितमस्ति। तच्च 13 वर्षीयया बालिकया निर्मितमस्ति। भवन्तः एतद् ज्ञात्वा आश्चर्यान्विताः भवेयुः यत् एतया दिव्यांगबालिकया वर्णचित्रम् एतत् मुखेन निर्मितं वर्तते। रुचिकरः विषयः, एतेषां चित्राणां निर्माणं भारतीयैः न अपि तु इजिप्ट देशीयैः छात्रैः कृतम्। कतिपय सप्ताहेभ्यः पूर्वम् इजिप्ट देशस्य प्रायः 23,000 विद्यार्थिनः एकस्यां चित्रकर्म प्रतियोगितायां सहभागं कृतवन्तः। तत्र तैः भारतीय संस्कृति संसूचकानि अथ उभयोः देशयोः ऐतिहासिक संबंध संसूचकानि च वर्णचित्राणि रचनीयानि आसन्। एतस्यां प्रतियोगितायां सहभागकर्तॄन् सर्वान् अपि योजनान् अपि अहं प्रशंसामि। तेषां रचना कौशलस्य यावती अपि प्रशंसा क्रियेत तावत् न्यूना एव। सखायः, संयुक्तराज्य अमेरिका देशस्य दक्षिणप्रभागे पराग्वे इत्याख्यः एकः देशः अस्ति। तत्र निवसतां भारतीयानां संख्या प्रायः 1,000,000 अपि न स्यात्। पराग्वे देशे एकः अद्भुतः प्रयासः जायमानः वर्तते। तत्र स्थिते भारतीय दूतावासे एरिका ह्यूबर इत्येषा निःशुल्कम् आयुर्वेदपरान् चिकित्सोपचारान् परामृशति। आयुर्वेद संबद्धान् परामर्शान् प्राप्तुं स्थानीयाः अतिमात्रम् एनां मिलन्तः वर्तन्ते। भवतु नाम यत् एरिका ह्यूबर इत्येषा इंजीनियरिंग इति अभियान्त्रिक्याः अध्ययनं कृतवती, परं तस्याः मनः तु आयुर्वेदे एव रमते।
असौ आयुर्वेदस्य विविध पाठ्यक्रमान् अधीतवती अथ च गच्छता कालेन तस्मिन् क्षेत्रे निष्णाता जाता। सखायः अयमस्माकं सर्वेषां कृते गर्वविषयः अस्ति यत् विश्वस्य प्राचीनतमासु अन्यतमा तमिलभाषा अस्ति। अथ प्रत्येकमपि भारतीयः एतस्याः भाषायाः सन्दर्भे गर्वम् अनुभवति। विश्वस्मिन् विद्यमानेषु देशेषु एतस्याः अध्येतॄणां संख्या सततं वर्धमाना अस्ति। विगतमासस्य अवसाने फिजी देशे भारतप्रशासनस्य सहयोगेन तमिल शिक्षणम् आरभत। विगतेषु 80 वर्षेषु तावत् प्रथमः अयम् अवसरः अस्ति यदा फिजी देशे तमिलभाषायाः प्रशिक्षिताः शिक्षकाः एनां भाषां शिक्षयन्तः वर्तन्ते। अहमेतत् ज्ञात्वा प्रसन्नताम् अनुभवामि यत् अद्यत्वे फिजी देशस्य विद्यार्थिनः तमिलभाषाम् अथ तत्संस्कृतिं च शिक्षितुं रुचिमन्तः सन्ति। सखायाः एताः वार्ताः एताः घटनाः केवलं सफलतायाः कथाभूताः नैव वर्तन्ते, एषा अस्माकं सांस्कृतिकरिक्थस्य गाथाः सन्ति। एतानि उदाहरणानि अस्मान् गर्वान्वितान् कुर्वन्ति। कलातः आयुर्वेदपर्यन्तं भाषातः सङ्गीतं यावत् च भारते तावन्मात्रिकं वर्तते यद्धि विश्वस्मिन् विश्वे प्रसृतं भवति। सखायाः अस्मिन् शरदर्तौ आदेशं क्रीडासौष्ठवसम्बद्धानि कार्याणि प्रचलन्ति। अहं प्रसन्नोऽस्मि यत् जनाः सौष्ठवम् आत्मीयायाः दिनचर्यायाः भागत्वेन स्वीकुर्वन्ति। काश्मीरे स्की क्रीडातः आरभ्य गुजराते वात्ताट् उड्डयनपर्यन्तं सर्वत्र क्रीडानाम् उत्साहः दृश्यते। #Sunday on Cycle अपि च #Cycling Tuesday सदृशैः अभियानैः द्विचक्रिका चालनम् अभिवर्धते। सखायाः अधुनाहं भवद्भ्यः अपूर्वमेकं तथ्यं वक्तुम् इच्छामि यदस्माकं देशे आगच्छत् परिवर्तनं युवमित्राणाम् उत्साहानुरागं प्रदर्शयति। अपि भवन्तः जानन्ति यदस्माकं बस्तर क्षेत्रे अद्वितीया एका ओलम्पिक स्पर्धा आरब्धा अस्ति। आम् बन्धवः, बस्तरे प्रथमतः आयोजितेन ओलम्पिक इत्यनेन अत्रेकं नूतनावर्तनं जायते। बस्तर ओलम्पिक क्रीडानां स्वप्नः साकारीभूतः इति मम कृते अतीव परितोषविषयः वर्तते। भवन्तः इदमपि ज्ञात्वा सुखमनुभविष्यन्ति यत् एतत् सर्वं तस्मिन् क्षेत्रे सञ्जायते यद्धि कदाचित् माओवादिनां हिंसायाः साक्षी अवर्तत। बस्तर ओलम्पिक क्रीडानां शुभङ्करः अस्ति वनमहिषः, पार्वत्यसारिका च। अत्र बस्तरस्य समृद्धसंस्कृतेः दर्शनं भवति। अस्य क्रीडामहाकुम्भस्य मूलमन्त्रः करसायता बस्तर बरसायता बस्तर इति ख्यापितः अस्ति। अस्य भावः अस्ति क्रीडिष्यति बस्तरः जेष्यति बस्तरः। प्रथमास्वेव बस्तर ओलम्पिक क्रीडासु 7 जनपदानां 1,65,सहस्र संख्याकैः क्रीडकैः भागः गृहीतः। एतद्धि केवलं संख्यादत्तमेव नास्ति, अस्माकं यूनां संकल्पस्य गौरवगाथा अप्यस्ति। अस्मिन् अवसरे अस्माकं युवजनैः आस्कन्द धनुर्विद्या, पिच्छकन्दुक, चरणकन्दुक, यष्टिक्रीडा, भारोत्तोलन, मुष्टामुष्टि, कबड्डी, खो-खो, हस्तकन्दुकादि क्रीडासु प्रतिभा प्रदर्शनं विहितमस्ति। एतेषु कारिकश्यपस्य विवरणं मह्यं बहु प्रेरयति। लघुग्रामतः आगतया कारिमहाभागया धनुर्विद्यायां रजतपदकं विजितमस्ति। असौ वदति यत् बस्तर ओलम्पिकेन अस्मभ्यं न केवलं क्रीडाङ्गणम् अपितु जीवने अग्रेसरणस्य अवसरोऽपि प्रदत्तः अस्ति। सुकमायाः पायल कवासीवर्यायाः कथनम् अतीव प्रेरणास्पदमस्ति। प्रासक्षेपस्पर्धायां स्वर्णपदकं जितवती पायलः कथयति यत् अनुशासनेन परिश्रमेण च किमपि लक्ष्यम् असम्भवं न भवति। सुकमायाः दोरनापालस्य पुनेमसन्ना इत्यस्य कथा तु नूतनभारतस्य कृते उत्प्रेरणगाथा वर्तते। कदाचित् नक्सलीनां प्रभावे आपतितः पुनेमवर्य अद्य चक्रासन्दिकाचालने पदकानि जयति। तस्य साहसोत्साहः सर्वेषां कृते प्रेरणास्पदमस्ति। कोडाग्रामस्य धनुर्विद् रञ्जू सोरीवर्यः बस्तरस्य युवादर्शत्वेन वृतः अस्ति। असौ मन्यते यत् बस्तर ओलम्पिक स्पर्धाः दूरस्थक्षेत्राणां युवजनेभ्यः राष्ट्रियफलके आगमनस्य अवसरान् उपपादयति।
सखायः बस्तर ओलम्पिक् स्पर्धा केवलं क्रीडायोजनमेव नास्ति, एषा विकासस्य क्रीडानां च समागममञ्चः अप्यस्ति, यत्र अस्माकं युवानः आत्मनः प्रतिभापरिष्कारं नूतन भारतस्य निर्माणं च कुर्वन्ति। अहं भवद्भ्यः साग्रहं कथयामि यत् स्वीयेषु क्षेत्रेषु एतादृशीनां क्रीडानाम् आयोजनं प्रोत्साहयन्तु। क्रीडिष्यति भारतं जेष्यति भारतम् इत्यत्र स्वीयक्षेत्रस्य क्रीडाप्रतिभानां विवरणं संविभाजयन्तु। सहैव च स्थानीयानां क्रीडाप्रतिभानां विकासार्थम् अवसरान् उपपादयन्तु। स्मरन्तु, क्रीडनेन न केवलं शारीरिकः विकासः भवति, अपि तु अत्र समाहितः खेलनभावः समाजयोजनस्य अपि शक्तमाध्यमं वर्तते। तर्हि बहु क्रीडन्तु, बहु विकसन्तु च। मम प्रियाः देशवासिनः, भारतस्य विशिष्टम् उपलब्धिद्वयम् अद्य विश्वस्य अवधानम् आकर्षयति। एतयोः विषये श्रुत्वा भवन्तः अपि गर्विताः अनुभविष्यन्ति। एते सफलते स्वास्थ्य क्षेत्रे अधिगते स्तः। प्रथमोपलब्धिः मलेरिया रोगं विरुध्य प्राप्ता अस्ति। मलेरिया रोगः 400 वर्षेभ्यः मानवानां कृते प्रमुखाह्वानं समवर्तत। स्वातन्त्र्यकालेऽपि एषः अस्माकं पुरतः आपतितासु दुर्धर्षतमासु स्वास्थ्य समस्यासु अन्यतमा अवर्तत। एकमासतः 5 वर्षवयोजुषाणां बालानां प्राणहरेषु संक्रामकरोगेषु मलेरिया इत्यस्य स्थानं तृतीयमस्ति। परमहम् अद्य सन्तोषेण कथयामि यदस्माकं देशवासिभिः मिलित्वा अस्य आह्वानस्य दृढतया प्रतीकारः विहितोऽस्ति। विश्व स्वास्थ्य संघटनस्य विवरणानुसारेण भारते 2015 तः 2023 वर्षपर्यन्तं मलेरिया रोगस्य विवरणेषु अनेन च दुष्पादितानां मरणानां संख्यायां प्रतिशतं 80 उपक्षयः विहितः। एषा कापि सामान्योपलब्धिः नास्ति। अस्य सर्वाधिकः सुखदपक्षः अस्ति यद् एतत् साफल्यं जनसहयोगेन वाप्तमस्ति। भारतस्य सर्वेषु भागेषु प्रतिजनपदम् अस्मिन् अभियाने सहभागित्वं निर्व्यूढम्। अद्यतः 4 वर्षपूर्वं यावत् मलेरिया रोगः असमस्य जोरहाटस्य चायोद्यानवासिनां चिन्तायाः बृहत् कारणम् अवर्तत। परं यदा एते जनाः अस्योन्मूलनार्थम् एकीभूताः तदा पर्याप्तं साफल्यम् अधिगतम्। आत्मनः प्रयासेषु ते प्रविधिना साकं सामाजिक माध्यमानामपि प्रभूतोपयोगं कृतवन्तः। तथैव हरियाणा राज्यस्य कुरुक्षेत्र जनपदेनापि मलेरियोपशमनार्थम् उत्कृष्टं प्रतिमानं स्थापितमस्ति। अत्र मलेरिया परिवीक्षणार्थं जनसहभागित्वम् अतीव सफलतया अनुप्रयुक्तम्। लघुनाटकैः आकाशवाणी सन्देशैश्च जागृतिः प्रसारिता, येन मशकानां प्रजननं न्यूनीकर्तुं बहु साहाय्यं जातम्। अशेषदेशे तादृशैः एव प्रयासैः वयं मलेरियारोधि संघर्षं द्रुततरं कर्तुं समर्थाः जाताः। सखायः आत्मनः प्रबोधनेन दृढनिश्चयेन च वयं किम् अधिगन्तुं शक्नुमः इत्यस्य अपरम् उदाहरणं कर्कटरोगविरुद्धः संघर्षः अस्ति। विश्वस्य सुप्रसिद्धायाः लैन्सेट् इति चिकित्सापत्रिकायाः अध्ययनं वस्तुतः अतीव आशाकरमस्ति। अस्याः पत्रिकायाः अनुसारेण साम्प्रतं भारते कर्कटरोगस्य समये एव चिकित्सारम्भस्य सम्भावना प्रभूता जाता अस्ति। समये चिकित्सायाः अर्थः अस्ति निदानस्य 30 दिनेषु एव उपशमनप्रयासानाम् आचरणं सुनिश्चितं भवेदिति। अस्मिंश्च आयुष्मान् भारत योजना इत्यनेन महती भूमिका निर्विढा अस्ति। अस्याः योजनायाः कारणेन प्रतिशतं 90 कर्कटरोगपीडिताः समये एव चिकित्साम् आरब्धुं समर्थाः जाताः। एतत् सम्भवं जातं यतो हि पूर्वं धनाभावेन निर्धनरोगिणः कर्कटरोगस्य निदाने चिकित्सायां च संकोचं कुर्वन्ति स्म। अधुना आयुष्मान् भारत योजना तेषां कृते महत् सम्बलं जातमस्ति। अधुना ते अग्रे आगत्य स्वीयचिकित्सायै प्रयासम् आरभन्ते। आयुष्मान् भारत योजना इत्यनेन कर्कटरोगस्य चिकित्सायाम् आर्थिक समस्या बहुधा न्यूनीकृता अस्ति। अद्यत्वे जनाः काले एव कर्कटरोगस्य चिकित्सा विषये पूर्वापेक्षया अधिकतरं जागरूकाः सञ्जाताः। एषोपलब्धिः यावती अस्माकं स्वास्थ्य सेवा व्यवस्थायाः चिकित्सकानां, परिचारिकाणां, प्राविधिकानां च कर्मकराणाम् अस्ति,
तावत्येव अस्माकं नागरिकाणां भगिनी भ्रातॄणां चाप्यस्ति। सर्वेषां प्रयासैः कर्कटरोगस्य पराजयस्य सङ्कल्पः दृढतरः जातः। अस्याः सफलतायाः श्रेयः तेषां सर्वेषां कृते गच्छति यैः जागृतिप्रसारणे स्वीयं महनीयं योगदानं विहितम्। कर्कटरोगं विरुध्य विधीयमाने संघर्षे एकः एव मन्त्रः अस्ति, जागृतिः, सक्रियत्वम्, आश्वासनं च। जागृतेः अर्थः कर्कटरोगस्य लक्षणविषये अभिज्ञानं, सक्रियतायाः भावः अर्थात् समये निदानं, चिकित्सा चास्ति। एवमेव आश्वासनस्य अर्थः अस्ति रोगिणां कृते सर्वविधसाहाय्यस्य उपलब्धेः विश्वासः इति। आगच्छन्तु वयं सर्वे मिलित्वा कर्कटरोगविरुद्धमेनं संघर्षं सत्वरम् अग्रे सारयाम, अधिकाधिकानां च रोगिणां साहाय्यं कुर्याम। मम प्रियाः देशवासिनः, अद्याहं भवद्भ्यः ओडिशा राज्यस्य कालाहण्डी जनपदस्य तादृशस्य प्रयासस्य विषये वक्तुमिच्छामि यत्र जलानां संसाधनानां च न्यूनतायां सत्यामपि सफलतायाः नूतनगाथा लिख्यमाना अस्ति। एषा कालाहण्डी इत्यस्य शाकक्रान्तिः अस्ति, यत्र कदाचित् कृषकाः प्रवासार्थं बाध्याः अवर्तन्त। तत्रैव अद्य कालाहण्डी इत्यस्य गोलामुण्डाखण्डः शाकानां केन्द्रत्वेन स्थापितोऽस्ति। एतत् परिवर्तनं कथं जातम्? अस्य आरम्भः केवलं 10 कृषकाणां लघुसमूहेन आरब्धः। अनेन समूहेन मिलित्वा कृषक उत्पाद संघः स्थापितः। कृषिकार्येषु आधुनिकप्रविधेः उपयोगः आरब्धः। अद्य च तेषां सङ्घटनं कोट्यधिकरूप्यकाणां व्यापारं करोति। अद्यत्वे 200 कृषकाः एतेन अभियानेन सम्बद्धाः जाताः, येषु 45 महिला कृषकाः अपि वर्तन्ते। एते जनाः मिलित्वा 200 प्रहेलक्षेत्रे रक्तफलानां, 150 प्रहेलभूमौ च कारवेलवानाम् उत्पादनं कुर्वन्ति। अधुना अस्य सङ्घटनस्य वार्षिक व्यापारः 1.5 कोटिरूप्यकाधिकतरः जातः अस्ति। अद्यत्वे कालाहण्डी उत्पादितानि शाकानि न केवलं ओडिशायाः विविध जनपदेषु अपितु अन्येषु राज्येष्वपि प्राप्यन्ते। तत्रत्याः कृषकाः अधुना आलुकानां, पलाण्डूनां चोत्पादनस्य नूतनाः युक्तीः अधिगच्छन्ति। सखायः कालाहण्डी जनपदस्य एतत् साफल्यम् अस्मान् शिक्षयति यत् दृढनिश्चयेन सामूहिकप्रयासेन च किं न कर्तुं शक्यते। अहं भवद्भ्यः सर्वेभ्यः अध्यर्थयामि यत् स्वीयेषु क्षेत्रेषु कृषकोत्पादसङ्घान् प्रोत्साहयन्तु, कृषकोत्पादसङ्घैः सम्भूय तान् सुदृढान् कुर्वन्तु। स्मरन्तु, लघ्वारम्भेणापि बृहत् परिवर्तनं सम्भवति। अस्माभिः केवलं दृढसङ्कल्पः, समूहभावश्च धारणीयः भवति। सखायः, अद्य मन की बात प्रसारणे अस्माभिः श्रुतं यत् कथमस्माकं भारतं विविधतायाम् एकतया साकम् अग्रे सरति। क्रीडाक्षेत्रं भवतु, विज्ञानं वा, स्वास्थ्यं स्यात्, शिक्षा वा, भारतं प्रत्येकं क्षेत्रे नूतनम् ऊर्ध्वत्वम् अधिगच्छति। अस्माभिः कुटुम्बरूपेण मिलित्वा प्रत्येकम् आह्वानं सम्मुखीकृतं, नूतनाश्च सिद्धयः अधिगताः। 2014 वर्षे आरब्धस्य मन की बात प्रसारणस्य 16,100 प्रकरणेषु मया दृष्टमस्ति यद् एतत् प्रसारणं देशस्य आहत्य शक्तेः जीवत् विवरणं सञ्जातमस्ति। भवद्भिः सर्वैरपि एतत् प्रसारणम् आत्मीकृतम्, अङ्गीकृतं चास्ति। प्रतिमासं भवद्भिः अत्र स्वीयविचाराः, प्रयासाश्च संविभाजिताः। कदाचित् कस्यचित् युवनवोन्मेषकस्य युक्त्या ध्यानाकर्षितं, कस्याश्चिच्च पुत्र्याः उपलब्धिना गौरवम् अनुभूतम्। इदं हि भवतां सर्वेषामेव सहभागित्वमस्ति यद्धि देशस्य प्रत्येकं कोणतः सकारात्मकोर्जां सम्भूय आकर्षयति। मन की बात कार्यक्रमः अस्याः एव अविकल्पोर्जायाः संवर्धनस्य मञ्चः सञ्जातोऽस्ति। साम्प्रतं च 2025 वर्षस्य द्वारध्वनिः श्रूयते। आगामिनि वर्षे वयं मन की बात माध्यमेन अधिकानामपि प्रेरणास्पद प्रयासानां संविभाजनं विधास्यामः। अहं विश्वस्तोऽस्मि यत् देशवासिनां सकारात्मकचिन्तनेन, नवोन्मेषभावेन च भारतं नूतनोन्नतिम् अधिगमिष्यति। भवन्तः स्वीयान् परिवेशगतान् अपूर्वप्रयासान् #मन की बात इत्यत्र संविभाजयन्तु। अहं जानामि
यदा आगामि वर्षे मन की बात माध्यमेन परस्परं संविभाजयितुम् अस्माकं पार्श्वे प्रभूतं विवरणं भवेत्। भवद्भ्यः सर्वेभ्यः 2025तमस्य वर्षस्य प्रभूताः शुभकामनाः विलसन्तु तराम्। स्वस्था भवन्तु, सुखिनः सन्तु, फिट इंडिया अभियाने सम्मिलिताः भवन्तु, आत्मानं च सुष्ठु कुर्वन्तु। जीवने भवन्तः सर्वेपि प्रगतिशीलाः भवन्तु। बहवः धन्यवादाः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।